य इमेति चतुर्दशर्चस्य सोक्तस्य भवनो विश्वकर्मा ऋषिः विश्वकर्मा देवता त्रष्टुप् छन्दः द्वितीया विराट रूपा। ओम य इमा विश्वा भुवनानि जह्वदृशिर्होतान्यसीदत्पितानाः स आशिषा द्रविणमिच्छमानः प्रथमच्छदवराङ् आविवेश किं सिदासीदधिष्ठानमारम्भणम् गतमत्सित् कथासीत् यतो भूमिम् जनयन् विश्वकर्मा विद्यामूर्णोन्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् सम्बाहुभ्याम् धमति सम्पतत्रैर्द्या वा भूमि जनयन् देवजेकाः किं स्विद्वनङ्क उस वृक्ष आसयतोद्या वा पृथिवीनिष्टतक्षुः मनीषिणो मनसा पृच्छते तु तद्यदध्यतिष्ठद्भुवनानि धारयन् या ते धामानि परमाणि या वमाया मध्यमा विश्वकर्मन्नु ते मा शिक्षा सखिभ्यो हविषस्वधावस्वजस्व तन्वम् वृधानः विश्वकर्मन् हविषा वा वृधानस्वजस्व पृथिवी मुतद्याम् मुह्यन् त्वन्ये अभितो जना आस इहास्माकम् मघवा सूर्यस्तो वाचस्पतिम् विश्वकर्माणमूतजे मनोजुवं वाजे अद्याहुवेमा स नो विश्वा निगवनानि जोषद्विश्वशम् भूरवसे साधुकर्मा चक्षुषः पिता मनसा हि धीरो घृतमेने अजनन्नम्रमाने यदेदन्ता अददृहन्त पूर्व आदिद्या वा पृथिवी अप्रथेताम् विश्वकर्मा विबना आद्विघा आया धाता विधाता परभूत सन्द्रक तेषामिष्टा निसमिषा मदन्ति जत्रा सप्तऋषेन् पर एकमाहुः यो नः पिता जनिता यो विधाता धामा निवेद भुवनानि विश्वा यो देवानान्नामधा एक एव तम् सम्प्रश्नम् भुवनायन्त्यन्या त आयजन् तद्रविणम् समस्पार्शयः पूर्वे जनितानो न भूना असोर्ते सोर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमानि परो दिवा पर एना पृथिव्या परो देवेभिरसुरैर्यदस्ते कं स्विद्गर्भम् प्रथमं दध्र आपो यत्र देवाः समपश्यन्त विश्वे तमिद्गर्भम् प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभावध्येकमर्पितम् यस्मिन् विश्वानि भुवनानि तस्थुः न तम् विदाथय इमा ददानान्यद्युष्माकमन्दरम् बभूव नीहारेण प्रावृता जल्प्या च सुतृप उक्थशासश्चरन्ते ॐ शान्तिः शान्तिः शान्तिः।